नमो नमः। हिमसंस्कृतवार्तायां भवतां सर्वेषां स्वागतम्। अहमस्मि कमलशर्मा। सम्प्रति मुख्यवार्ताः श्रूयन्ताम्। प्रधानमन्त्री नरेन्द्रमोदी भारतीयजनतादलस्य मुख्यालये सदस्यता अभियानस्य आरम्भं कृतवान्। ब्रूनेई सिङ्गापुरयोः त्रिदिवसीययात्रायै प्रस्थानं करिष्यति प्रधानमन्त्री। वस्त्रमन्त्रालयस्य सहयोगेन राष्ट्रीय फैशन प्रौद्योगिकी संस्थया 14 दिवसीया प्रदर्शनी छाप इति नवदेहल्याम् आरब्धा। मन्त्रालयेन उक्तं यत् एषा प्रदर्शनी संस्थायाः छात्राणां, पूर्वविद्यार्थिनां, शिल्पिनां च सृजनात्मकसहकार्यं प्रतिबिम्बयति। अस्यां प्रदर्शन्यां देशस्य सर्वेभ्यः शिल्पिनः, हस्तकरघा बुनकराः, निर्माणकर्तारः च भागं ग्रहीष्यन्ति। हिमाचलविधानसभाध्यक्षस्य कुलदीपसिंह पठानिया विरुद्धम् अविश्वासप्रस्तावस्य कर्मचारिभ्यः वेतन पेन्शन अदत्तस्य कारणेन कार्यं स्थगयितुं प्रस्तावम् अङ्गीकृत्य भाजपाविधायकदलं राजभवनं गतवान्। नेता प्रतिपक्षस्य जयरामठाकुरस्य नेतृत्वे राज्यपाल शिवप्रतापशुक्लं ज्ञापनपत्रं प्रदत्तवान्। पेरिस् पैरालिम्पिक् क्रीडायां बैडमिण्टन् पुरुष एकल क्रीडायां SL तृतीयवर्गे नीतीशकुमारः स्वर्णपदकं प्राप्तवान्। एतदतिरिक्तं योगेश कथुनिया पुरुषस्य डिस्कस् थ्रो इति स्पर्धायां रजतपदकं प्राप्तवान्। ध्यातव्यं वर्तते यत् पैरालिम्पिक् क्रीडायां भारतेन अधुना यावत् 2 स्वर्णपदके 3 रजतपदकानि 4 कांस्यपदकानि च प्राप्य आहत्य 9 पदकानि प्राप्तानि सन्ति। इति वार्ताः। अधिकविस्ताराय अस्माकम् अन्तर्जालपुटसङ्केतं himsanskrit.com इति पश्यन्तु। धन्यवादः। जयतु संस्कृतं, जयतु भारतम्।